अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रियः कान्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये द्वितीयः उभयलिङ्गपादः। तत्र षष्ठम् अहिकुण्डलाधिकरणम्। अत्र यथा जीवेन सह परमपुरुषस्य अंशांशिभावः तथा प्रकृत्या सह अपि अचिता सह अपि परमपुरुषस्य अंशांशिभावः एव इति साध्यते। यथा अहं जीवः परमपुरुषस्य अंशः शरीरं, तथा प्रकृतिः प्रपञ्चः अचेतनप्रायमिदम् अचेतनं जगदपि परमपुरुषस्य शरीरम्। अणु रेणु तृण काष्ठादिरूपेण परिदृश्यमानं निखिलमपि घटपटादिकं सरित्समुद्रादिकं वृक्षतरुगुल्मादिकं पाषाणादिकं सिकतादिकं निखिलमपि परमपुरुषस्य शरीरम् अंशः। अतः अचिद्ब्रह्मणोरपि अंशांशिभावः एव भगवान् परमपुरुषः अपि चित् जीवः प्रत्यगात्मापि चित्। अतः चिदोः अनयोः चिद्रूपयोः परब्रह्म जीवयोः अंशांशिभावः यथा वर्तते तथैव अचेतनरूप जगत् एवञ्च परमपुरुषः इति अनयोरपि अंशांशिभावः एव इति साध्यते। उभयव्यपदेशात् वहिकुण्डलवत् प्रकाशाश्रयद्वा आश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च इति चतुस्सूत्रात्मकम् इदम् अधिकरणम्। अचिद्ब्रह्मणोः अपि अहिकुण्डलवत् एव सम्बन्धः। अहिकुण्डलम् इति चेत् अहेः सर्पस्य आदिशेषस्य कुण्डलम्। आदिशेषः कुण्डलवत् एकत्र स्थिरो भवति, यथा विस्तारो भवति तदानीं दीर्घो भवति। जगदपि इदं पूर्णरूपेण परमपुरुषे कुण्डलवत् लीनं भवति कारणावस्थायां। यदा कार्यावस्था भवति, प्रपञ्चावस्था भवति, जगद्रूपेण विस्तारं प्राप्नोति।
अहिः सर्पः आदिशेषः स एव कुण्डलवत् सूक्ष्मरूपेण अवतिष्ठते, कुण्डलाकारं प्राप्य स एव इतः यत्र क्वापि गन्तव्यं येन केनापि अन्येन जीवेन सह युद्धादिकं कोलाहलादिकं कर्तव्यं तदानीं तु दीर्घशरीरो भवति, तदानीम् अन्यत्र गच्छति। यथा सर्पः विस्तारं प्राप्नोति तथा अयं परमपुरुषः अपि कारणावस्थायां सूक्ष्मरूपेण स्वशरीरे एव विस्तृतम् इदम् अंडकोटिब्रह्माण्डात्मकं जगत् कुण्डलवत् स्वस्मिन्नेव लीनं करोति। सृष्ट्यवस्थायां, जगदवस्थायां, प्रपंचावस्थायां विस्तृतरूपेण अनंत स्थिररसरूपेण प्रपंचरूपेण विस्तारं प्राप्नोति। अतः परमपुरुषः एव प्रपंचस्वरूपः, अत एव परं ब्रह्म पूर्णपुरुषोत्तमः विश्वरूपः इत्युच्यते। तदेव विश्वरूपं दर्शनं। संपूर्णं प्रपंचं परमपुरुषशरीररूपेण अवधानेन दर्शनं करोति चेत् विश्वरूपदर्शनम् अभूत्। तत्तादृशं दर्शनम् अर्जुनस्य कृते भगवान् श्रीकृष्णः स्वयं युद्धक्षेत्रे व्यदर्शयत्। तत्तादृशं दर्शनमेव अस्माभिः सर्वत्र सर्वथा भाव्यम् इति विश्वरूपदर्शनं नाम प्रपंचस्यैव परिपूर्णस्य परमपुरुषशरीररूपेण दर्शनं। संपूर्णं प्रपंचमेव अंडकोटिब्रह्माण्डमेव भगवत्स्वरूपरूपेण दर्शनं कर्तव्यम् इत्याकारकम् आदेशम् अस्मत्कृते उपासनार्थं परमपुरुषः गीतोपदेशे अनुगृह्णाति। अतः प्रपंचेन सह अपि परमपुरुषस्य कृते अंशांशिभावरूपः सम्बन्धः। प्रपंचः परमपुरुषस्य अंशः, परमपुरुषः अंशी। परमपुरुषः परं ब्रह्म शरीरी, अयम् अंडकोटिब्रह्माण्डरूपः विस्तृतः स्थिररसरूपः अयं प्रपंचः। चतुर्दश भुवनात्मकः अयं प्रपंचः। शरीरम् इदानीं तद्वक्ति द्वे वाव ब्रह्मणो रूपे इत्यादिना उपदिष्टम् अचिद्वस्तुनो ब्रह्मस्वरूपत्वं किं ब्रह्मस्वरूपस्यैव अचिद्रूपेण परिणामात् भवति उत परस्मिन् ब्रह्मणि अचिद्वस्तुनि च एकजातियोगात् अथ जीववत् ब्रह्मशरीरतया ब्रह्मविशेषणत्वेन इति संशयः। द्वे वाव ब्रह्मणो रूपे परा चैव परा च इत्यादिना तत्र वक्ति। ब्रह्मणः इदं रूपद्वयम् इदं जगद्रूपं परमपुरुषस्य। तदानीं जगत् परमपुरुषस्य स्वरूपं इति चेत् तदेव तदीयं स्वरूपं वा अथवा स्वरूपमेव एवं रूपेण परिणमते वा
अथवा यथा तदीयः अंशभूतः जीवः स्वकीय ज्ञानादि गुणेन विकासं प्राप्य विस्तारं प्राप्नोति तथा इदम् अचित्तत्वमपि अंशरूपेण भूत्वा विस्तारं प्राप्नोति वा इति संदेहः। नाम अचित्तत्वं परमपुरुषस्य स्वरूपं भवति वा, अचित्तत्वं परमपुरुषस्य परिणामरूपं भवति वा, अचित्तत्वं परमपुरुषस्य अंशरूपं भवति वा इति त्रिकोटिकः संशयः। परब्रह्म कारणरूपेण वर्तते, कार्यरूपेण भवति। कार्यरूपेण भवति तदानीं चेतनोपि विस्तारं प्राप्नोति, अचेतनमपि विस्तारं प्राप्नोति। चेतनम् इत्याकारकं तु चेतनस्तु परमपुरुषः अपि चेतनः, एषोऽपि चेतनः, अतः द्वयोः तयोः चित्वेन रूपेण साजात्यं वर्तते, समानजातीयत्वं वर्तते। अतः सः चिद्रूपेण विस्तारं प्राप्नोति, जीवरूपेण विस्तारं प्राप्नोति, शरीररूपेण अंशरूपेण विस्तारं प्राप्नोति इति तु उक्तम्। इदानीम् अचित्तत्वं तु परमात्मतत्त्वात् अत्यन्तं विरुद्धं तत्त्वम्, अचेतनं तत्, जडरूपं तत्, परमात्मा तु चेतनः। अतः चेतनरूपेण अचेतनरूपेण प्रपञ्चरूपेण परमपुरुषस्य स्वरूपमेव परिवर्तते, अथवा परमपुरुषस्य स्वरूपम् अचेतनरूपेण परिणामं प्राप्नोति। यथा मृत् घटरूपेण परिणामं प्राप्नोति। मृदवस्थायां मृदि जलाहरणसामर्थ्यं नासीत्, यदा च घटावस्थां प्राप्नोति तदानीं जलाहरणसामर्थ्यं भवति। एवं प्रपञ्चरूपेण परिणामं प्राप्नोति इति केचन वदन्ति। अतः तमपि संशयरूपेण उपादाय अत्र दर्शयति। अचेतनं परमपुरुषस्य परिणामः अथवा अचेतनं परमपुरुषस्य स्वरूपम् आहोस्पित् अचेतनं परमपुरुषस्य अंशः। परमपुरुषस्य स्वरूपमेव, यतोहि श्रुतिर्वक्ति अहं ब्रह्मास्मि, तत्त्वमसि, अयमात्मा ब्रह्म, ब्रह्मैवेदं सर्वम् इति वाक्यमपि अस्ति। इदं सर्वं ब्रह्मैव, ब्रह्मस्वरूपमेव इति। ब्रह्मस्वरूपमेव प्रपञ्चः, ब्रह्मस्वरूपमेव प्रपञ्चः इति चेत् प्रपञ्चे अचेतनमपि ब्रह्मस्वरूपमेव इति स्यात्। ब्रह्मस्वरूपं तु भवितुं नार्हति। ब्रह्मस्वरूपं तु अचेतनरूपेण कथं भवति? यतोहि ब्रह्मस्वरूपं सर्वथा चेतनं ज्ञानघनं। तर्हि अचेतनं ब्रह्मस्वरूपं न, अपि तु ब्रह्मपरिणामः। यतोहि परमात्मा प्रतिज्ञां करोति अहमेव बहु भवामि इति, बहुस्यां प्रजायेयेति। अतः बहुविधरूपेण अहमेव भवामि इति चेत् परमपुरुषः एव अचेतनरूपेण परिणामं प्राप्नोति। तदपि योग्यं न भवितुमर्हति, यतोहि परमपुरुषः चेतनः अचेतनरूपेण कथं परिणामं प्राप्नोति? अचेतनात् अचेतनमेव परिणतं भवितुमर्हति, अचेतनस्वरूपेणैव परिणतं भवितुमर्हति, चेतनरूपेण तु न। चेतनमपि अचेतनरूपेण परिणामं न प्राप्तुं शक्नोति, अतः परिणामोऽपि न भवितुमर्हति। अतः
चेतनरूपेण परमपुरुषः स्वकीयम् अंशमेव एवं परिणामयति। स्वयम् अचेतनरूपेण न भवति, स्वयम् अचेतनरूपेण परिणाममपि न प्राप्नोति। स्वस्य अंशं, स्वस्य विशेषणं, स्वस्य शरीरमेव अचेतनं प्रपंचरूपेण विस्तारयति। अंशस्यैव विस्तारः इति युक्तियुक्तं सिद्धान्तम् उपपादयितुं त्रिकोटिकं संशयम् आदौ दर्शयित्वा वक्ति। अचिद्वस्तुनः ब्रह्मस्वरूपत्वम् अथवा ब्रह्मस्वरूपस्यैव अचिद्रूपेण परिणामः आहोस्पित् ब्रह्मणि अचिद्वस्तुनि च एकजातियोगात् एवञ्च ब्रह्मणि अचिद्वस्तुनि च एकजातीयत्वं पदार्थत्वेन रूपेण तद्वारा भवति आहोस्वित् जीववत् ब्रह्मशरीरतया इति चतुष्कोटिकः संशयः ब्रह्मविशेषणत्वेन गुणत्वेन इत्यर्थः। अचिद्रूपेण परिणामं प्राप्नोति इति प्रथमः पक्षः। कोटित्रयमेव ब्रह्मस्वरूपस्यैव अचिद्रूपेण परिणामः, ब्रह्मस्वरूपस्यैव परस्मिन् ब्रह्मणि अचिद्वस्तुनि एकजातीयत्वयोगात्, ब्रह्मस्वरूपस्यैव जीववत् ब्रह्मशरीरतया ब्रह्मविशेषणत्वेन इति कोटित्रयमेव। तत्र प्रथमकोटिः यदा ब्रह्मैव अचिद्रूपेण परिणमते, ब्रह्मैव अचिद्रूपेण परिणामं प्राप्नोति। कुतः? भिन्नाभिन्नत्वरूप उभयव्यपदेशोपपत्तये। तत्र श्रुतौ अचित् प्रपञ्चः परमपुरुषात् भिन्नः इत्यपि उपपादयति। कुत्रचित् प्रपञ्चः एवञ्च परमपुरुषः इदमुभयमपि एकमेव इत्यपि वक्ति। ब्रह्मैवेदं सर्वमिति वक्ति। एवञ्च नेह नानास्ति किञ्चन इति वक्ति। अतः अभेदः अपि बहुत्र अस्ति, भेदः अपि बहुत्र वर्तते। भिन्नाभिन्नत्व उपपत्तये प्रपंचेन सह भेदोपि अस्ति, प्रपंचेन सह अभेदः अपि उपपद्यते इति उपपादयति। अतः तदुभयमपि समर्थितं भवेत् खलु। अतः ब्रह्मैव अचिद्रूपेण परिणामं प्राप्नोति, तदेव परिणामं प्राप्नोति। अतः तदेव इदं परिणामः जातः, अतः तदन्यः यशः अन्यः। तस्य इदं परिणामस्वरूपं कस्य? ब्रह्मस्वरूपस्य। अतः ब्रह्मस्वरूपं भिन्नं, परिणतं भिन्नं। मृत्तिका भिन्ना, घटः भिन्नः, परन्तु मृदेव घटरूपेण परिणामं प्राप्तम्। अतः मृदयं घटः इति उच्यते। अतः अभेदोऽपि अस्ति, अभेदः अपि उपपद्येत, भेदोऽपि उपपद्येत इति उभयमपि उपपन्नं भवेत्। अतः एवं रूपेण उपपादनं। हलो हरे कृष्ण। तथा तु सति ब्रह्मणो निर्दोषत्वादिकं बाध्येत इति एकजातियोगेन इति द्वितीयः पक्षः। भिन्नाभिन्नत्व उपपत्तये ब्रह्मैव अचिद्रूपेण परिणामं प्राप्नोति इति चेत्, घटरूपेण परिणामं प्राप्नोति मृत्तिका इति चेत् मृत्तिका विकारं प्राप्नोति इत्यर्थः। एवं ब्रह्मस्वरूपमेव प्रपञ्चरूपेण परिणामं प्राप्नोति, अचिद्रूपेण परिणामं प्राप्नोति इति चेत् परिणामः इत्यायाति चेत् विकारः ब्रह्मणि आयाति। तर्हि निर्विकारं ब्रह्म इति कथं स्यात्? अतः ब्रह्मणि विकारः इति चेत् ब्रह्मणि विकाररूपः दोषः। अतः
निर्दोषत्वादिकं बाध्येत अतः एकजातियोगेन अचिद्वस्तुनि च एकजातियोगात् परस्मिन् ब्रह्मणि अचिद्वस्तुनि च एकजातियोगात् परब्रह्म एवञ्च अचिद्वस्तु इदमुभयमपि तत्र अस्ति। वस्तुतः तत् परं ब्रह्म चेतनम्, इदं तु अचेतनं। तयोः उभयोः अपि एकजातियोगात् परब्रह्मणि तत्र अचिद्रूपेण परिणामः। अचिद्ब्रह्मणोः अंशांशिभावो नास्ति। इदमपि पदार्थतत्त्वं तदपि पदार्थतत्त्वम्। अतः पदार्थत्वेन रूपेण एकजातियोगः अस्ति। उभयोः एकजातीयत्वं कथं वर्तते? पदार्थत्वं तदपि पदार्थं खलु, वस्तु खलु, तत्त्वं खलु तदपि। तत् चित् चित्वेन अचित्वेन यद्यपि एकजातीयत्वं नास्ति, परन्तु पदार्थत्वेन रूपेण तु अस्ति एव, वस्तुत्वेन रूपेण। अतः एवं रूपेण द्वितीयः पक्षः तदानीं निर्दोषत्वं न भवति। निर्दोषत्वाक्षेपः वक्तुं न शक्यते। तदपि ब्रह्मैव जगद्रूपेण भवति इति चेत् एतदपि पदार्थतत्त्वं तदपि पदार्थतत्त्वं वस्तुत्वेन रूपेण तयोः द्वयोः ऐक्यं वर्तते। अतः तत्र परिणामः इत्येवं रूपेण भवति चेदपि विकारदोषत्वादि विचारः न भवति। पदार्थत्वेन रूपेण उभयमपि एकमेव। एवं तस्य एकजातीयत्वयोगेन जगद्ब्रह्मणोः सम्बन्धः इत्येवं रूपेण चिन्तयामः चेत् निर्दोषत्वादिकं यदुक्तं तत्तु न भवति। परन्तु आत्मैवेदं सर्वं ब्रह्मैवेदं सर्वम् इति ब्रह्मस्वरूपस्यैव सर्वशब्दवाच्यत्वव्यपदेशबाधः स्यात्। तदानीं सर्वं ब्रह्म इत्याकारकं वाक्यमस्ति खलु। तदानीं जातियोगेनैव तत् ब्रह्मतत्त्वम् इति तु न भवति, वस्तुतत्त्वम् इति तु न भवति। सर्वं ब्रह्म इति वक्तव्यं चेत् अचेतनमपि ब्रह्म भवेत्। तदानीं कथं वक्तुं शक्यते? जातियोगेन वक्तुं न शक्यते खलु। जातित्वं तु वस्तुत्वेन रूपेण अस्ति। इदं सर्वं वस्तु इति वदामः चेत् तदानीं क्लेशो नास्ति। इदं सर्वं पदार्थम् इति वदामः चेत् तदानीमपि क्लेशो नास्ति। परन्तु इदं सर्वं ब्रह्म इत्येवं रूपेण अभेदेन व्यपदेशः अस्ति। इदं सर्वं ब्रह्म, आत्मा इदं सर्वम्, आत्मैवेदं सर्वम् इति ब्रह्मस्वरूपस्यैव सर्ववाच्यत्वव्यपदेशः, सर्वशब्दवाच्यत्वव्यपदेशः स्यात्, व्यपदेशबाधः स्यात्। न हि एकैव गो व्यक्तिः खण्डो गौः, मुण्डो गौः, पूर्णशृङ्गो गौः इत्यादि सर्वगो व्यक्तिवाचकशब्दैः अभिधीयते। एक एव गोव्यक्तिः खण्डो गौः न भवति। यस्य शृङ्गं खण्डितं, यस्याः गोः गावः शृङ्गं खण्डितं, सा एव खण्डागौः, खण्डगौः। मुण्डितं चेत् मुण्डो गौः। पूर्णरूपेण शृङ्गो अस्ति चेत् पूर्णशृङ्गो गौः। यदि पूर्णरूपेण शृङ्गः जातित्वेन रूपेण तु सर्वं समानं, गोव्यक्तित्वेन रूपेण, गोत्वजातित्वेन रूपेण। अतः स्पष्टयति यत् एक एव गोव्यक्तिः खण्डोऽपि भवेत्, मुण्डोऽपि भवेत्, पूर्णशृङ्गोऽपि भवेत् इति तु न भवति।
यद्यपि गोव्यक्तिः वाचकशब्दैः तत्र गोत्वजातिः अस्ति इति कृत्वा वक्तुं न शक्यते। अतः जीवस्य इव जीवः यथा ब्रह्मतत्त्वस्य शरीरं तथा अचेतनमपि ब्रह्मविशेषणरूपेण अचिद्वस्तु अपि ब्रह्मशरीररूपेण अंशरूपेण भवति। तदानीम् अंशः एव परिणामं प्राप्नोति, विकारः अंशे तिष्ठति। अंशी परं ब्रह्म विकारं न प्राप्नोति, निर्विकारं भवति। तत् निर्विकारो भूत्वा अन्तर्यामिरूपेण सर्वत्र व्याप्य भवति। पूर्वमपि व्याप्तम्, इदानीमपि व्याप्तं। पूर्वं कारणे व्याप्तम्, इदानीं कार्ये व्याप्तं भवति। अतः तदानीं निर्विकारत्वश्रुतिः अपि रक्षिता भवति। परं ब्रह्मैव प्रपञ्चरूपेण भवति इत्याकारकवाक्यमपि रक्षितं भवति। एवं शरीरशारीरीभाव उपपादक श्रुतिवाक्यान्यपि सर्वाण्यपि रक्षितानि भवन्ति। एवञ्च निर्विकारत्वश्रुतिः अपि रक्षिता भवति। भेदव्यपदेशः अभेदव्यपदेशः इत्येवं रूपेण यत् वाक्यादिकम् आगच्छति तत् सर्वमपि रक्षितं भवति। शरीरशरीरीभावेन अनयोः द्वयोः अपि सम्बन्धः अङ्गीक्रियते चेत् इदं शरीरविशिष्टम् एकम् अभिन्नम्, अतः एकं ब्रह्म इत्यपि वक्तुं शक्यते। चिदचिद्विशिष्टम् एकं ब्रह्म। चित् अचित् इति अनयोः द्वयोः अपि ईश्वरेण सह अंशांशिभावसम्बन्धस्यैव विद्यमानत्वात् अंशः अन्यः, अंशी अन्यः। अतः भेदोऽपि रक्षितो भवति। अतः भेदाभेदयोः श्रुत्युक्तयोः द्वयोः अपि परिरक्षणार्थम् अचिदा सह अपि परमपुरुषस्य परब्रह्मतत्त्वस्य अंशांशिभावः एव अङ्गीकार्यः। तदेव अत्र अभिधीयते। अतः ब्रह्मशरीरतया ब्रह्मविशेषणत्वेन जीववत् इदम् अचिदपि ब्रह्मांशमेव, अचिदः अपि ब्रह्मांशत्वमेव इति राद्धान्तः। ब्रह्मविशेषणत्वेन अचिद्वस्तुनोऽपि ब्रह्मांशत्वमिति राद्धान्तः इति सिद्धान्तः। सूत्रार्थस्तु तुशब्दः अवधारणे उभयव्यपदेशात्तु उभयव्यपदेशादेव भेदव्यपदेशात् अभेदव्यपदेशादपि इत्यर्थः। भेदोऽपि व्यपदिष्टः अभेदोऽपि व्यपदिष्टः, अत एव हेतोः अचिद्वस्तुनः अपि ब्रह्म अंशत्वमेव ब्रह्मशरीरत्वमेव न ब्रह्मस्वरूपत्वं न ब्रह्मजातीयत्वम् इत्यर्थः। ब्रह्मस्वरूपस्यैव अचिद्रूपेण अवस्थानं कुतः नानात्व एकत्व उभयव्यपदेशात् भेद अभेद उभयव्यपदेशात्। नानात्वमपि उपदिष्टम् एवञ्च एकत्वमपि उपदिष्टं। ब्रह्म एकमित्यपि उक्तं, विशिष्टम् एकम्। ब्रह्म एवञ्च अचित् ब्रह्म एवञ्च चित् सर्वमपि भिन्नं नाना इत्यपि उपदिष्टम्। अतः भेदाभेदयोः उभयोः अपि व्यपदेशात्। प्रकाशाश्रयवद्वा तेजस्वात् अथवा
अनन्तरोक्तव्यावृत्त्यर्थः। वा तेजस्त्वात् प्रकाशाश्रयवत्। प्रकाशः एवञ्च आश्रयः, तदाश्रयः। प्रकाशः एवञ्च तदाश्रयः कः? तेजः, दीपः। दीपस्य प्रकाशः, दीपस्य प्रकाशस्य कृते आश्रयभूतः दीपज्वाला। तयोः द्वयोः यथा तेजस्त्वेन रूपेण एकजातीययोगात् अभिन्नत्वं भिन्नत्वं च भवति, एवं अचिद्ब्रह्मणोः द्वयोः अपि यद् ब्रह्म शरीरत्वेन रूपेण, ब्रह्म अंशत्वेन रूपेण यद् अचिद्ब्रह्मणोः अपि भिन्नत्वम् अभिन्नत्वम् उभयमपि भवति। अचित् जगत् प्रपञ्चः परमपुरुषस्य अंशोऽपि भवति। अचित् जगत् परमपुरुषस्य परमपुरुषेण सह अभिन्नरूपेणापि भवति। तेजस्वेन रूपेण अभिन्नत्वं यथा तथा। अतः प्रकाशाश्रयवद्वा एवं अचिद्ब्रह्मणोः शरीरशरीरभावः इत्यर्थः। अथवा वा इति पुनः पक्षद्वयव्यावृत्त्यर्थः। एतदुभयमपि परित्यज्य अन्यदपि वक्तुं शक्यते। तत्किमिति चेत् पूर्ववत्, यथा पूर्ववत् उक्तं तथा इत्यर्थः। पूर्वं किमुक्तं? द्वितीये अध्याये तृतीये पादे उक्तम् अंशो नानाव्यपदेशात्। नाना इति व्यपदेशात् इदं जगत् अंशरूपेण भवति। एवञ्च अपरमपि सूत्रं प्रकाशादिवत्तु नैवं परः इति। तदपि किमर्थं प्रोक्तमिति चेत् उभयव्यपदेशोपपत्तये एकत्वम् एवञ्च नानात्वम् उभयमपि तत्र उपपादितं भवेत्, तदर्थं प्रोक्तम्। इदं सम्पूर्णं जगत् चिदचिद्विशिष्टं ब्रह्म एकं। चित्वेन नानात्वम् अचित्वेनापि नानात्वं चित् अचित् इत्येवं रूपेण भेदस्य विद्यमानत्वात् तत्र भेदोऽपि अस्ति। अनेन परमपुरुषे ईश्वरे निर्दोषत्वमपि साधितं भवति। ब्रह्मणः निर्दोषत्वसिद्धये च प्रकाशजातिगुणशरीरवत् पृथक् सिद्ध्यनर्हविशेषणतया जीवस्य ब्रह्मांशत्वमुक्तम्। प्रकाशजातिगुणशरीरवत् तत्र एकजातीयत्वमपि अस्ति। एवञ्च परमपुरुषस्य कृते एतत् विशेषणमपि भवति। परमपुरुषस्य कृते गुणरूपेणापि भवति। अतः पृथक् सिद्ध्यनर्हविशेषणतया गुणः, अस्माकं गुणः रूपादिकं तत्र भवति, परन्तु पृथक् सिद्धं न भवति। पृथक् सिद्ध्यनर्हविशेषणं तत्। एवं जीवस्य ब्रह्मांशत्वं, ब्रह्म जीवेन सह अविनाभावसम्बन्धं प्राप्नोति। कारणावस्थायामपि तस्मिन्नेव भवति, कार्यावस्थायामपि तस्मिन्नेव भवति। स्वयमेव विस्तारं प्राप्नोति। यथा अस्मिन् पटे श्वेतं रूपं वर्तते, तद्रूपं गुणरूपेण वर्तते। उत्पत्त्यवस्थायामपि तस्मिन्नेव भवति, नाशावस्थायां नाशपर्यन्तमपि तस्मिन्नेव भवति। यावता उत्पन्नं तावता रूपं
पटेन सहैव भवति, यावान् नाशः तावत्पर्यन्तमपि पटेन सहैव तद्रूपं विशेषणं भवति, गुणः। एवं परमपुरुषेण सह अचित्तत्वं वा भवेत्, चित्तत्वं वा भवेत्, अविनाभावसम्बन्धेन विशेषणरूपेण रूपवत् तेन सहैव वर्तते। अतः परं ब्रह्मापि नित्यं, विशेषणरूपं चित्तत्वमपि नित्यं, विशेषणरूपम् अचित्तत्वमपि नित्यं। सूक्ष्मावस्थायां सूक्ष्मचिदचिद्विशिष्टं ब्रह्म, स्थूलावस्थायां प्रपञ्चावस्थायां स्थूलचिदचिद्विशिष्टं ब्रह्म। तदानीमपि शरीरमेव, इदानीमपि शरीरमेव, तदानीमपि अंशे एव, इदानीमपि अंशे एव। तदंशत्वं, गुणत्वं, विशेषणत्वम् अविनाभूतम्। अत एव वदति पृथक् सिद्ध्यनर्हम् अपृथक् सिद्धम्। पृथक् स्थातुमेव न शक्नोति, तस्मिन्नेव भवति, तथापि तत्र भिन्नमेव। रूपम् एतस्मिन्नेव भवति, तथापि पटः अन्यः रूपमन्यत्। रूपत्वेन रूपेण, गुणत्वेन रूपेण रूपं पटात् भिन्नं, द्रव्यत्वेन रूपेण पटः गुणात् भिन्नः। एवं परमपुरुषात् भिन्नः अयम् अचेतनः, अचेतनत्वेन रूपेण परमपुरुषात् भिन्नः, परन्तु सर्वदा कारणावस्थायां, कार्यावस्थायां च सूक्ष्मरूपेण स्थूलरूपेण च तेन सह अविनाभूतं, विना न भवति, पृथक् सिद्ध्यनर्हम्, पृथक् न वितिष्ठते। अतः अचिद्वस्तुविशिष्टं तदानीमेव ब्रह्मैवेदम् इति उच्यते। जीवस्य ब्रह्म अंशत्वमपि भवति, एवम् अचिद्वस्तुनोऽपि ब्रह्म अंशत्वम्। अचिद्वाचि शब्देनापि अचिद्वस्तुविशिष्टं ब्रह्मैव अभिधीयते। तदानीम् आत्मैवेदं सर्वं, ब्रह्मैवेदं सर्वम् इति व्यपदेशः कीदृशः? अभेदव्यपदेशः अपि उपपद्यते। विशेषणविशेष्ययोः स्वरूपस्वभावभेदः अस्ति। विशेषणं जीवः, विशेषणम् अचित्, विशेष्यं परब्रह्म, परब्रह्मस्वरूपं भिन्नं, जीवस्वरूपं भिन्नं, जीवानां स्वरूपं भिन्नं, अचेतनस्य स्वरूपं भिन्नं, अचेतनानां स्वरूपं भिन्नं। अतः भेदः अपि अस्ति, भेदोऽपि उपपद्यते। स्वरूपस्वभावभेदज्ञापनाय विशेषणविशेष्ययोः विशेषणविशेष्यौ इति निष्कृष्य भेदेन व्यपदेशः। तद्विशेषणं, तद्विशेष्यं, विशेष्यस्वरूपस्य तस्मिन् विद्यमानत्वात् तद्विशेष्यं भवति। विशेषणस्वरूपस्य, गुणस्वरूपस्य, क्वालिटी इत्येवं रूपेण विद्यमानस्य अंशस्वरूपस्य एतस्मिन् विद्यमानत्वात् एतत् विशेषणम्। अतः उभयमपि विशेषणत्वेन विशेष्यत्वेन च भिन्नमेव भवति। अतः भेदव्यपदेशोऽपि उपपद्यते। अत एव उक्तं क्षरन्तु अमृतं, क्षरन्तु अविद्या, अमृतन्तु विद्या, विद्या विद्ये ईशते यस्तु सौम्यः सोऽन्यः। विद्या विद्ये ईशते, विद्या एवञ्च अविद्या। क्षरम् अविद्या, क्षरं नाशप्रायं कर्म इत्यर्थः। विद्या ज्ञानं, तत् ज्ञानस्वरूपं जीवे अस्ति। अतः जीवः अमृतशब्दवाच्यः। अचेतनं तु क्षरं,
एतदुभयमपि ईशते नियमनं करोति चेतन अचेतनयोः द्वयोः अपि नियमनं यः करोति अन्तर्यामिरूपेण भूत्वा सः एताभ्यां द्वाभ्याम् अन्यः यतोहि सः अधिकारी नियमनकर्ता अध्यक्षः सः अन्यः इति स्पष्टरूपेण भेदः उपपादितः श्रुतौ अतः भेदोऽपि रक्षितः भवेत् अतः भेदोऽपि उपपन्नः भवेत् यदि भेदोऽपि उपपन्नः भवेत् अभेदोऽपि उपपन्नः भवेत् तदानीं चिद्वस्तुनोः चिद्ब्रह्मणोः इव अचिद्ब्रह्मणोः अपि अंशांशिभावः एव ग्राह्यः अंशांशिभावः गृह्यते चेदेव अंशांशिनोः शरीरशरीरिणोः उभयोः विशिष्टरूपम् एकत्वमपि उपपादयितुं शक्यते शरीरत्वेन रूपेण शरीरित्वेन रूपेण विशेषणत्वेन रूपेण विशेष्यत्वेन रूपेण च स्वरूपे भेदस्य विद्यमानत्वात् भेदोऽपि उपपादयितुं शक्यते उपपन्नो भवति सः अन्यः अतः परमपुरुषः अन्यः एताभ्यां द्वाभ्याम् अन्यः अतः एतयोः द्वयोः विद्यमानः दोषः तस्मिन् न भवति अचेतनमपि परिणामं प्राप्नोति चेतनमपि परिणामं प्राप्नोति चेतने स्वभावपरिणामः भवति अचेतने स्वरूपपरिणामः एव भवति नाम मृत्तिका घटरूपेण भवति तन्तुः पटरूपेण भवति विकारं प्राप्नोति स्वरूपेणैव विकारः स्वरूपे एव विकारः जीवः सः अपि कार्यरूपेण भवति सः अपि प्रपञ्चे विस्तारं प्राप्नोति परन्तु तदीयस्वभावे विकारः स्वभावे यद्गुणे ज्ञाने तदीयं ज्ञानादिकं विकासं प्राप्नोति सङ्कोचं प्राप्नोति परमपुरुषस्य ज्ञाने स्वभावेऽपि विकारो नास्ति स्वरूपेऽपि विकारो नास्ति सः केवलम् अन्तः प्रविष्टः शास्ता जनानां सर्वात्मा इत्येवं रूपेण नियमनकर्तृरूपेणैव भवति तदीयैः दोषैः अयं स्पृष्टः न भवति परमात्मान्तर्यामी अतः निर्दोषत्वमपि रक्षितं भवति ब्रह्मणः तदेव उक्तं सोऽन्यः इति ब्रह्मणः निर्दोषत्वमपि दर्शितं सः अन्यः खलु एताभ्याम् अतः एताभ्याम् अन्यत्वात् एतयोः विद्यमानः दोषः तस्मिन् न भवति प्रतिषेधाच्च स वा एष महानजः आत्मा अजरः अमरः एतस्मिन् दोषः प्रतिषिद्धः अपि अयं महान् अजः अयं महान् महानयम् आत्मा एतस्मिन् महति आत्मनि परमपुरुषे जरा नास्ति अजरः अयं मरणं नास्ति अयम् अमरः नास्य जरया एतज्जीर्यति जरायाः उत्पत्तिमपि सः परमपुरुषः एव करोति यतोहि सर्वकारणं सर्वस्यापि कारणमिति चेत् जरायाः अपि कारणम् अस्य जरया एतत् न जीर्यते एतत् जीर्णं न भवति कुतः एतस्मिन् जरा नास्ति अयं विगतः जरः अयं विगतः मृत्युः मृत्युरपि नास्ति तस्मिन् विजरो विमृत्युर्विशोको अधिगत्सः उच्यते खलु ब्रह्मणः अचिद्धर्मप्रतिषेधाच्च
अचिति यद्धर्मः अस्ति जरादिकं एतस्मिन् शरीरे भवति खलु, मृत्युर्भवति खलु, तत् किमपि एतस्मिन् नास्ति परे ब्रह्मणि। अतः विशेषणविशेष्य भावेनैव अंशांशि भावः। केवलं विशेषणमेतत्, तद्विशेष्यं विशेष्ये परमपुरुषे जरादिकं नास्ति। अतः सः अमरः, अमृत्युः, अजरः। अतः विशेषणे विद्यमान जरामरणादि दोषः विशेष्ये प्रतिषिद्धः न भवति इत्येवं रूपेण निषेधः एव प्रोक्तः। अतः अपि हेतोः अनयोः द्वयोः अंशांशि भावः एव। अनयोः द्वयोः स्वरूपभावः वा एकजातीयत्वभावः वा कथमपि न भवितुमर्हति। साक्षात् अंशांशि भावेनैव अनयोः द्वयोः अपि अवस्थानम् एवञ्च अचिद्ब्रह्मणोः अपि अंशांशि भावः एव। कथं? चिद्ब्रह्मणोः इव इति उभयव्यपदेशात् त्वहि कुण्डलवत् प्रकाशाश्रयवद्वा तेजस्त्वात् पूर्ववद्वा प्रतिषेधाच्च इति अहिकुण्डलाधिकरणम्। अथ पराधिकरणं तदग्रिमे वर्गे आलोकयामः। किञ्चित् दीर्घमधिकरणं, कदाचित् एकस्मिन्नेव वर्गे अधिकं समयम् उपादाय परिपूरयितुं शक्नुमः।